சாம்பிரதம், அதாவது இப்பொழுது வேதமாதாவின் கருணை எனும் 13 பாகங்கள் முடிந்துவிட்டன. இதுவானது 14வது பாகம் ஆரம்பிக்கப்படுகிறது. சம்ஸ்கிருத பாஷையிலேயே கிரந்தம் இருப்பதால் கிரந்த ரச்சயிதாக்களுடைய மனசு குளிர வேண்டுமென்றால் நாம் அவர் பயன்படுத்தின பாஷையையே பயன்படுத்த வேண்டும் என்கிற ஒரு நியதியானது இருக்கிறபடியால் சம்ஸ்கிருத பாஷையிலேயே இந்த விஷயமானது வெளியிடப்படுகிறது. எல்லோருக்கும் புரியும்படியான சரள சம்ஸ்கிருதத்திலேயே அடியேனது உபன்யாசம் இருக்கிறது. அடியேனை பற்றி சில வரிகள். பாரத ராஷ்டிரபதி சன்மானம், மறுபடியும் ஆந்திர பிரதேச சர்க்காரினால் ஞான சரஸ்வதி எனும் விருதும், ஸ்ரீ காஞ்சி காமகோடி பரமாச்சாரிய சுவாமியினால் ஸ்வர்ண கங்கண பகுமானமும் பெற்றவன் டாக்டர் செல்லம் ஸ்ரீனிவாச சோமயாஜிகள், திருப்பதி. ஓம் தஸ்மாதக்னிஹோத்ரஸ்ய யஜ்ஞக்ரதோஹ தஸ்மாத் தர்ஷபூர்ணமாசயோர்யஜ்ஞக்ரதோஹ தஸ்மாத் சாதுர்மாஸ்யானாம் யஜ்ஞக்ரதோஹ தஸ்மாத் பசுபந்தஸ்ய யஜ்ஞக்ரதோஹ தஸ்மாத் சௌம்யஸ்ய அத்வரஸ்ய யஜ்ஞக்ரதோஹ. வேதபுருஷாய நமः. லக்ஷணஞானசம்பன்னே சூக்தவர்ணமயாத்மனே சப்தபிரம்மாவிதானாய வேதபும்சே நமோ நமः. இது शिक्षावचनं. प्रथमम् उक्तं वेदवाक्यम्, अनन्तरं यद् उक्तं तद् शिक्षावचनम्. इतः पूर्वं त्रयोदशे भागे वर्णक्रमाध्ययनम् अधिकृत्य मया उक्तं. तदेव इदानीम् अनूद्य पुनर्विचारयामः वर्णक्रमाध्ययनम् अधिकृत्य. तत्र अचः परे विशेषोऽस्ति पादमात्रं विधीयते पूर्वकालो द्विमात्रश्चेत् एकव्यञ्जनमेव यत् इति शिक्षावचनम् उक्तं. तद् अत्र लक्षणज्ञैः अवश्यम् अवधेयम्. इदं वचनं तावत् प्रतिप्रसववचनम्. ஏனெனில் द्राविडभाषायामपि उच्यते ह्रस्वार्धकालं व्यञ्जनं व्यञ्जनं वर्धमात्रिकम् इति प्रतिपाद्य सर्वत्र अर्धमात्रिकमेव व्यञ्जनानाम् उक्तं, परन्तु अस्वरव्यञ्जनं नित्यम् अणुमात्रं प्रयुज्यते इति च उक्तं. तदनन्तरं विधिं प्रति पुनः प्रसूयते, उत्पद्यते, पुनरपि विधीयते इति प्रतिप्रसवविधायकं सूत्रम् इत्युच्यते. महर्षिणा पाणिनिनापि संज्ञा च परिभाषा च विधिर्नियम एव च अतिदेशोऽधिकारश्च षड्विधं सूत्रलक्षणम् इत्युक्तम्. अल्पाक्षरमसन्दिग्धं सारवद्विश्वतोमुखम् अस्तोभमनवद्यं च सूत्रं सूत्रविदो विदुः इति उक्तं. तथा च इदानीं वर्णक्रमशब्दार्थः प्रथमम् उक्त्वा अनन्तरम् उच्यते. वर्ण्यन्ते व्यक्तं ध्वन्यन्ते इति वर्णाः अकारादयः. वर्ण्यन्ते व्यक्तं ध्वन्यन्ते इति वर्णाः अकारादयः.
क्रमो पादविक्षेपे इत्यस्मात् धातोः उत्पन्नः क्रम्यते वर्णस्वरादिकं नियम्यते इति क्रमः। तथा च वर्णानां क्रमः वर्णक्रमः अक्षराणाम् आनुपूर्वी इत्यर्थः। तत्र अयमेव विशेषः। अचस्वराः इत्युक्तम्। अज्वर्णानामपि स्वरशब्देनैव व्यवह्रियते। उदात्तादीनां स्वराणामपि स्वरशब्देनैव व्यवह्रियते। उभयोर्मध्ये को विशेषः इति चेत् उच्यते स्फुर् शब्दे इत्यस्मात् धातोः उत्पन्नः स्वरशब्दः उदात्तादयः। उच्चैरुदात्तः नीचैरनुदात्तः समाहारस्वरितः इति पाणिनिना महर्षिणा प्रदर्शितत्वात्। तथा च अयमेव शब्दः स्वर्यन्ते इति स्वराः। अजादयः अज्वर्णाः इत्यर्थः। स्वर्यन्ते स्वतन्त्रेण उच्चार्यन्ते इति स्वराः। तत्र महाभाष्यकारेण पतञ्जलिना तत्र उक्तं यस्वयं राजते तन्तु स्वरमाह पतञ्जलिः उपरि स्थायिनादेन व्यङ्ग्यं व्यञ्जनमुच्यते स्वतन्त्रेण उच्चार्यन्ते इति स्वराः। तत्र वर्णशब्दः अचां हलाम् उभयवाची। स्वरशब्दः अज्वर्णमात्रवाची अचस्वराः इति पृथक् निर्देशात्। वर्ण्यन्ते इति व्यक्तं ध्वन्यन्ते इति वर्णाः अकारादयः इत्येव विशेषः उभयोर्मध्ये। अनन्तरं ह्रस्वार्धकालं व्यञ्जनं त्वर्धमात्रिकम् इति वर्णविधायकं सूत्रं पुनः एवं परिष्क्रियते। विधिं प्रति पुनः प्रसूयते उत्पद्यते इति प्रतिप्रसवसूत्रवचनम् एवं रूपम्। अचः परे विशेषोऽस्ति। पादमात्रं विधीयते। पूर्वकालो द्विमात्रश्चेत् एकव्यञ्जनमेव यत् इति। अपि च न क्षरन्तीत्यक्षराः क्षरणम् अन्याङ्गतया चलनं न इति अक्षराः। द्वे वेदितव्ये यया तदक्षरम् अधिगम्यते क्षरा अक्षरा इति उपनिषदि च वर्तते। तस्मात् अक्षरशब्दः केवलम् अचस्वराः इति पाणिनिना महर्षिणा उक्तमेव विराजते सर्वत्र। वर्णशब्दः अलाम् अचां च उभयवाची इति वर्णः। तत्र प्रतिप्रसवविधायकं सूत्रं पाणिनिना अपि प्रदर्शितं। वर्णात्कारः इति एकं सूत्रं निर्माय तत्र वर्णात्कारः इत्यत्र सूत्रमेकं विधाय वर्णात् कारः तस्मादित्युत्तरस्य इति परिभाषावचनात् वर्णात् कारशब्दः पूर्वं विधीयते वा पश्चात् विधीयते वा इति संशये कार्ये सति पश्चादेव विधीयते तस्मादित्युत्तरस्य इति परिभाषणात्। अत एव अकारः ककारः चकारः इत्यादिकं सिद्ध्यति। एवं प्रकारेण विद्यमाने सति वेदे तावत् इदं नाङ्गीक्रियते। वर्णसमुदायादपि कारप्रत्ययो विधीयते इति।
अतएव ज्ञापयति इति प्रतिपाद्य उच्चैस्तरां वा वषट्कारः इति पुनः प्रसव सूत्रम् एकं विहितम् उपदिष्टम् आसीत्. अतएव तत्र भाष्यकारः, घटकारः, कुम्भकारः इति सर्वत्र कृन् प्रत्ययः. अत्र तावत् कारप्रत्ययः एव विधीयते. तथा च वर्णशब्दोपरि यदा कारप्रत्ययः विहितः तद्वदेव वर्णसमुदायादपि कारप्रत्ययं मन्यन्ते वैदिकाः. वेदे तथा प्रयुज्यमानत्वात् वषट्कारो वै गायत्र्यै वषट् वौषट् बड् बाड् इति सर्वत्र वर्णसमुदायादपि कारप्रत्यय एव. अत्र कृन् प्रत्ययो न इत्यपि इत्ययं विशेषोपि अवश्यं ज्ञेयः इति. एवमेव अनन्तरम् अन्यो विशेषः. तत्रैव ह्रस्वं लघु दीर्घं कुरु गुरु संयोगे परे च ह्रस्वं च गुरुसंज्ञं स्यात् इत्युक्तं. तत्र प्रातिशाख्यकारैः एवमेव विविच्य उदाहृतं. यद्व्यञ्जनान्दं यदु चापि दीर्घं संयोगपूर्वं च तथानुनासिकम् एतानि सर्वाणि गुरूणि विद्यात् शेषान्यतोऽन्यानि ततो लघूनि अव्यञ्जनान्दं यद्ह्रस्वम् असंयोगपरं च यत् अननुस्वारसंयुक्तम् एतल्लघुनिबोधत इति. तस्मात् गुरुलघ्वादिविज्ञानं तत्र पादमातृके व्यञ्जनज्ञानं दीर्घपूर्विकं ज्ञानम् इत्यादि सर्वं ज्ञात्वैव वर्णक्रमाध्ययनं कर्तव्यम् इति शिक्षाकाराणां प्रातिशाख्यकाराणां च मतम् अधिकृत्य इदानीं मया उपन्यस्तं. शाखायां प्रतिशाखं भवं प्रातिशाख्यम् इति भवार्थे यत्प्रत्यये आदिवृद्धौ प्रातिशाख्यम् इति शब्दनिष्पत्तिः एवं प्रकारेण निर्वचनं प्रदर्शितं भवति. तत्र इदं लक्षणं शुक्लयजुर्वेदे 15 शाखाः आम्नादाः किल. एतासु 15 शाखासु एकमेव प्रातिशाख्यं वर्तते. इदं निर्वचनं तत्र नैव उपयुज्यते. तत्र उक्तं किल परिणत्यान्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः इति सूत्रव्याख्याने विचित्रा हि सूत्रस्य गतिः. पाणिनीयाः पाणिनिशिष्याः इत्यर्थः इत्यत्र यथा व्यवहारः तथा अत्रापि विचित्रं हि प्रातिशाख्यसूत्रं प्रातिशाख्यं विस्तृतज्ञानम् एवमेव तद्वदेव अत्रापि प्रवर्तते इति न्यायः अवश्यं बोद्धव्यः. तस्मात् एवं सर्वं ज्ञात्वा वर्णक्रमाध्ययनपाठो वक्तव्यः इति वैदिकानां मध्ये प्रार्थनादिकं पुनः पुनः क्रियते. क्षाम्यन्तु भवन्तः इति. हिरण्येष्टको भवति. ओम शांति शांति शान्तिः. ओम एतावता 14 भागाः समाप्ताः. इतः परं 15 भागः अनुवर्तते. ओम सिगुम्भस्य लोमत्पिषिरिन्द्रियाणि अङ्गान्यात्मन्विषजातदश्विना आत्मानमङ्गैः समधात् सरस्वती. इन्द्रस्य रूपगं
शतमानमायुः। ॐ